तथापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। पूर्व दिने विचारितं यत् कथं पंडितराजेन काव्यस्य चत्वारः भेदाः कृताः। काव्यस्य पंचमः प्रकारः न संभवति एवं तृतीयः एव प्रकारः अपि न संभवति इति प्रतिपादितम्। अद्य अग्रिमः ग्रन्थः वर्तते यत्र उत्तमोत्तम काव्यस्य पंच प्रकाराः पंचभेदाः प्रतिपादिताः सन्ति। उत्तमोत्तम काव्यमेव प्राचीनैः आनन्दवर्धनादिभिः ध्वनि काव्यं कथ्यते। यत्र वाच्यापेक्षया मध्यवर्तिनः व्यङ्ग्यार्थस्य प्रधानता भवति। एतादृशम् उत्तमोत्तम रूपं यद्ध्वनिकाव्यं वर्तते तस्य अनेके भेदा भवन्ति। यथा काव्य प्रकाशे पंचाशदधिक सहस्र भेदाः प्रतिपादिताः सन्ति। वस्तुतः गुणीभूत व्यङ्ग्येन संकरे संसृष्टौ च सत्यां ध्वनेः असंख्याः भेदाः सन्ति, अनेके भेदाः सन्ति। तथापि अत्र ग्रंथकारः पंडितराजः वदति केचन प्रकाराः अत्र निरूप्यन्ते। अग्रिमः ग्रन्थः अस्ति तत्र ध्वनेः उत्तमोत्तमस्य असंख्य भेदस्य सामान्यतः केऽपि भेदा निरूप्यन्ते। ध्वनेः तत्र तेषु चतुर्विधेषु काव्येषु यः ध्वनिः अस्ति यद्ध्वनि काव्यम् उत्तमोत्तमम् उच्यते तस्य सामान्यतः सामान्येन केचन भेदाः अत्र रसगंगाधरे निरूप्यन्ते प्रयुज्यमानैः शब्दैः
बोध्यन्ते कीदृशस्य ध्वनेः तर्हि विशेषणं दत्तम् अस्ति असंख्य भेदस्य। असंख्याः भेदाः यस्य तस्य। यस्य भेदानां गणना दुष्करा अस्ति, गणना सारल्येन कर्तुं न शक्यते, तस्य असंख्य भेदस्य उत्तमोत्तमस्य ध्वनेः सामान्यतः केऽपि भेदाः निरूप्यन्ते। ते के भेदाः भवन्ति? तर्हि पूर्वम् उच्यते द्विविधो ध्वनिः। द्वे विधे प्रकारौ यस्य सः द्विविधः ध्वनिः भवति। ध्वनेः द्वौ प्रकारौ स्तः। तौ प्रकारौ कौ तदा उच्यते अभिधामूलः लक्षणामूलश्च। अभिधा वर्तते मूलम यस्य, अभिधा वर्तते मूलम आधारः यस्य सध्वनिः, एवं लक्षणा वर्तते मूलम आधारः निमित्तं यस्य सध्वनिः। ध्वनि काव्ये व्यंग्यार्थः भवति। सव्यंग्यार्थः व्यंजना व्यापारस्य विषयः भवति। अभिधा व्यापारेण वाच्यार्थः बोध्यते। व्यंजना व्यापारेण व्यंग्यार्थः। तत्र क्वचित् ध्वनि काव्ये पूर्वम वाच्यार्थः भवति। शब्दे अभिधा व्यापारः भवति। तदनन्तरं वाच्यार्थे ज्ञाते सति तेन वाच्यार्थेन व्यंजनया व्यंग्यार्थः बुध्यते। यह व्यंग्यार्थः चमत्कारी भवति। वाच्यापेक्षया प्रधानं च भवति। अत्र अभिधा व्यापारः पूर्वं वर्तते, तदनन्तरं व्यंजना व्यापारः आगच्छति। तो अत्र व्यंजना व्यापारस्य मूलम अभिधा वर्तते। यदि अभिधया वाच्यार्थः न बोध्येत तदा व्यंजना प्रवृत्तेः अवसरः एव न स्यात्। अतः अभिधामूलोऽयं ध्वनिः। किन्तु यत्र अभिधाबोध्यः वाच्यार्थः मुख्यार्थः
बाधितः भवति तदनन्तरं लक्षणा प्रवर्तते तल्लक्षणया बाधम अपाकर्तुं समर्थः अर्थः बोध्यते स लक्ष्यः उच्यते। पुनः लक्षणया यदा लक्ष्य अर्थः बोध्यते तदनन्तरं तत्र व्यञ्जना आगच्छति। अतः व्यञ्जनातः पूर्वं तत्र लक्षणा भवति। यथा कस्यचन वृक्षस्य मूलं पूर्वं भवति तदनन्तरं तस्मिन् मूले स्थितः वृक्षस्य शाखादिः जायते। तो शाखादीनां स्तम्भानां आधारः मूलं भवति। तथैव अत्र व्यञ्जनायाः व्यङ्ग्यार्थस्य मूलं भवति लक्षणा। इदम् उदाहरणं प्रसिद्धम् अस्ति गंगायां घोषः। अत्र गंगा पदेन अभिधया बोध्ये प्रवाह रूपे अर्थे घोषाधिकरणत्वं बाधितम्। अतः सामीप्य संबंधे प्रयोजने च सति लक्षणा आगच्छति। अतः लक्षणया अत्र प्रवाह रूपेण अर्थेन तटरूपः अर्थः बुध्यते। तटरूपे अर्थे बुद्धे सति ज्ञाते सति पश्चात् लक्षणया तत्र तटे प्रवाह धर्माणां शैत्यपावनत्वादीनां प्रतीतिः भवति। अत्र यदि तटस्य बोधनं लक्षणया न भवेत् तदा व्यञ्जनायाः उत्थानं न स्यात्। यदि गंगा तटे घोषः इति तटशब्देन अभिधया यदा तटरूपः अर्थः बोध्यते तदा तु तत्र लक्षणायाः अवसरः नास्ति। अतः व्यञ्जनापि तत्र न प्रवर्तते। तो गंगापदेन लक्षणया यदा तटस्य उपस्थिति भवति तदैव प्रयोजनबोधनाय व्यञ्जनायाः प्रवृत्तिः तत्र भवति। तो अभिधायाः अत्र लक्षणायां सत्यां व्यञ्जना प्रवर्तते तस्याम् असत्यां लक्षणा न प्रवर्तते। अत्र व्यञ्जना लक्षणायाः अन्वयं व्यतिरेकं च अनुविधत्ते। अतः लक्षणामूलः एष ध्वनिः उच्यते। इत्थं यत्र अभिधया
वाच्यार्थ बोधे सति झटिति व्यंजनया अन्यः अर्थः प्रतिपाद्यते, प्रतीयमानः अर्थः प्रतिपाद्यते, तत्र तु अभिधा मूलो ध्वनिः। किंतु यत्र लक्षणा प्रवृत्तेः अनन्तरं व्यंजनायाः प्रवृत्तिः तया व्यंजनया व्यंग्यार्थस्य बोधः तत्र लक्षणामूलः ध्वनिः भवति। इत्थम् अत्र ध्वनि शब्दस्य द्विधो ध्वनिः। अत्र ध्वनि शब्दस्य अर्थः काव्यं वर्तते। तत् काव्यम् अभिधामूलम् अर्थात् अभिधामूलो ध्वनि लक्षणामूलः ध्वनिश्च। एवं ध्वनेः पूर्वं द्वौ भेदौ भवतः। तत्र तयोः अभिधामूल लक्षणामूलयोः ध्वन्योः आद्यः त्रिविधः। आद्यः यः वर्तते प्रथमः अभिधामूलः ध्वनिः यः वर्तते स त्रिविधः भवति, त्रिधा भवति। अभिधामूलध्वनेः त्रयः भेदाः भवन्ति। रसवस्त्वलङ्कारध्वनिभेदात् अभिधामूलध्वनेः प्रथमः भेदः वर्तते रसध्वनिः, यत्र व्यंजनया रसः बोध्यते। तो रसरूपः व्यंग्यः यत्र बोध्यते, पुनः वस्तुरूपः व्यंग्यः। वस्तुरूपः व्यंग्यः कदाचित् विधिरूपः, कदाचित् निषेधरूपः, कदाचिच्च अनुभयरूपः भवति। पुनश्च क्वचित् अलङ्कारः एव वाच्यापेक्षया प्राधान्येन ध्वन्यते, व्यंजनया बोध्यते। इत्थम् अभिधामूलध्वनिः त्रिधा भवति। रसध्वनिः, वस्तुध्वनिः, अलङ्कारध्वनिश्च। अत्र अभिधामूलस्य ये त्रयः भेदाः, तत्र रसध्वनिः इति यत् वर्तते, तत्र रसशब्देन अलक्षक्रम ध्वनिः ग्राह्यः। रसः अलक्षक्रमः भवति इति पूर्वमपि किञ्चित् विचारितम्। अभिधया विभावादयः वाच्यार्थाः बोध्यन्ते, तदनन्तरं झटिति रसः व्यज्यते। अत्र व्यंजकवाच्य प्रतीतेः व्यंग्यरस प्रतीतेश्च पौर्वापर्यरूपः क्रमः सहृदयैः न लक्ष्यते न ज्ञायते। रसः वर्तते अलक्षक्रमः, अलक्षक्रमत्वं रसे भवति। रसशब्देन अत्र अलक्षक्रम
ध्वनिः ग्राह्यः। रसशब्दः अत्र अलक्ष्यक्रमस्य उपलक्षणं वर्तते। अत्र उपलक्षण शब्दस्य अर्थः वर्तते स्वबोधकत्वे सति स्वेतरबोधकत्वम्। यः पदार्थः स्वमपि बोधयति स्वेन सह अन्यमपि पदार्थं बोधयति तद उपलक्षणम् उच्यते। अत्र रसध्वनि शब्देन रसध्वनिस्तु बुध्यते एव, किन्तु रसध्वनौ अलक्ष्यक्रमत्वम् अस्ति। अतः तेन अलक्ष्यक्रमाः ये अन्ये सप्तध्वनयः सन्ति तेपि बुध्यन्ते। तत्र अलक्ष्यक्रमाः ध्वनयः अन्ये सन्ति भावः, यत्र प्राधान्येन देवादि विषया रतिः, व्यभिचारी भावश्च व्यज्यते, तत्र भावध्वनि भवति। तर्हि रसध्वनि पदेन अष्टौ अपि भेदा ग्राह्याः। रसध्वनिः, भावध्वनिः एवं तदाभासध्वनि। तयोः रसस्य भावस्य च आभासः। यत्र रसस्य आलम्बनादि विभावः अनुचितः भवति तत्र रसः न भवति, रसाभासः। यथा निशेषच्युत चन्दनम् इत्यत्र दूत्याः नायिकायाः परनायकं प्रति रतिः बोधिता भवति, अतः दूत्याः रतिः श्रृंगार रस शब्देन न वक्तुं शक्यते, अपितु रसाभासः वर्तते। एवं यत्र भावः अनौचित्येन प्रवर्तते तत्र भावाभासः। यथा कश्चित् भयेन शत्रुं स्तौति तर्हि तत्र शत्रुस्तवेन तत्र शत्रुं प्रति रतिः वस्तुतः नास्ति, रतिरूपः यः भावः तस्य आभासः भवति। तो काव्य प्रकाशे से उक्तं वर्तते तदा भाषा अनौचित्य प्रवर्तिता। एवं क्वचित् कस्यचित् भावस्य शान्तिः एव प्राधान्येन व्यज्यते, क्वचित् कस्यचित् भावस्य उदयः एव प्राधान्येन व्यज्यते, क्वचिच्च अनेकेषां भावानां सबलत्वं मिश्रणम् एव आस्वाद विषयः भवति, व्यज्यते। अतः अत्र अलक्ष्यक्रम रसध्वनि इति शब्देन एते अष्टौ भेदाः ग्राह्याः। तदेव उच्यते रसध्वनिः इति अलक्ष्यक्रमोपलक्षणात् इति पदं, रसध्वनिः इति पदं अलक्ष्यक्रमस्य उपलक्षणात् उपलक्षकत्वात् रसभाव
तदाभास भाव शांति भावोदय भाव सबलत्वानां ग्रहणम अत्र विवक्षितम्। एवं अभिधा मूलः यः प्रथमः रसध्वनिः वर्तते स तत्र रसशब्देन अलक्ष्यक्रमाः सर्वे एते अष्टौ गृह्यन्ते। इत्थम् अभिधामूलः ध्वनिः त्रिविधः भवति। रसः, वस्तु, अलङ्कारः इति रसध्वनिः, वस्तुध्वनिः, अलङ्कारध्वनिः। रसध्वनौ भावादीनामपि अलक्ष्यक्रमत्वेन प्रवेशः भवति। अग्रे अस्ति द्वितीयश्च द्विविधः। द्वितीयः यः वर्तते लक्षणामूलः स द्विविधः भवति। अर्थांतर संक्रमित वाच्यः, अत्यंत तिरस्कृत वाच्यश्च। यत्र लक्षणामूलध्वनौ वाच्यार्थः अर्थांतरे अन्यस्मिन् अर्थे संक्रमितः भवति, संक्रांतिं नीतः भवति, परिणतः भवति। तत्र अर्थांतर संक्रमित वाच्यः। एवं यत्र अत्यंतम अनुपयोगित्वात् वाच्यः अत्यंत तिरस्कृतं भवति, तत्र अत्यंत तिरस्कृत वाच्यः ध्वनिः। अर्थांतर संक्रमित वाच्यः अत्यंत तिरस्कृत वाच्यश्च। अर्थांतरे संक्रमितं प्रकरणादिना वक्त्रादि वैशिष्ट्येन अन्यस्मिन् अर्थे वाच्य भिन्नार्थे संक्रमितं वाच्यं यत्र सध्वनिः। एवं अत्यंतं तिरस्कृतं भवति वाच्यं यत्र सध्वनिः। इत्थं लक्षणामूलः यः ध्वनिः तस्य द्वौ भेदौ भवतः। अत्र अर्थांतर संक्रमित वाच्ये उपादान लक्षणामूलं भवति। तत्र प्रायेण विदन्ति एव उपादान लक्षणा तत्र भवति यत्र लक्षणा प्रयोज्ये शाब्दबोधे वाच्यार्थ विशिष्टः लक्ष्यार्थः विषयः भवति। उदाहरणं कुन्ताः प्रविशन्ति। अत्र कुन्त शब्दः शस्त्र विशेषस्य वाचकः वर्तते। स वर्तते अचेतनः, अतः प्रवेश क्रियायाम् अन्वयं स न लभते। अतः लक्षणया तत्र कुन्तधारिणः पुरुषाः कुन्तधारिणः लक्ष्यन्ते। तो लक्ष्यार्थः यः वर्तते
स केवलः पुरुषादिरूपः नास्ति अपितु कुंत विशिष्ट पुरुष रूपः अस्ति। तप्रवेश क्रियायां कर्तारः ये सन्ति पुरुषाः तद्द्वारा कुन्ताः भल्ल विशेषाः भल्लाः अपि प्रवेशं लभन्ते। अत्र कुन्त शब्दस्य वाच्यार्थः शस्त्र विशेषः, लक्ष्यार्थः वर्तते शस्त्र विशेषवान् भल्लधारिणः भल्लधारी पुरुषः। तो एतत्तु स्पष्टम् अस्ति। उपादान लक्षणा तत्र भवति यत्र अन्वये मुख्यार्थोऽपि गृह्यते। एतादृशे स्थले अर्थांतर संक्रमित वाच्य ध्वनि भवति। अत्र हि कुंत शब्दस्य यह वाच्यार्थः भल्लरूपः स अर्थांतरे भल्ल विशेष भल्लधारी पुरुष रूपे अर्थे प्रविष्टः वर्तते, संक्रांतः वर्तते। यथा कश्चन कीटाणुः शरीरे प्रविशति तर्हि उच्यते कीटाणु संक्रांतं शरीरं वर्तते। तथैव वाच्येन अन्वितः संक्रांतः अर्थः यत्र गृह्यते वाच्य विशिष्टः लक्ष्यार्थः यत्र भवति वाच्यस्य त्यागः न भवति। इयमेव उपादान लक्षणा अजहत् स्वार्था उच्यते। यत्र पदम स्वार्थम स्ववाच्यार्थम न जहाति, किंतु यत्र वाच्यार्थः अत्यंतम अनुपयोगी भवति तत्र स त्यज्यते। यथा गंगायां घोषः, अत्र घोषस्य अधिकरणत्वं तटे एव संभवति। अतः गंगारूपस्य मुख्यार्थस्य प्रवाहरूपस्य मुख्यार्थस्य आधाराधेय भावान्वये प्रवेशः न भवति। लाक्षणिकः बोधः भवति तटे बोधः घोषः। तट प्रतियोगिकः घोषानुयोगिकः। अत्र आधाराधेय भावः अस्ति। एवं यत्र मुख्यार्थः अन्वये त्यज्यते, मुख्यार्थः तात्पर्य विषयीभूते अन्वये न प्रविशति, तत्र अत्यंत तिरस्कृत वाच्य भवति इति अन्यत्र विचारितं वर्तते। अत्र उदाहरणस्य पृथक आवश्यकता न प्रतीयते, यतो हि प्रसंगः ध्वनिभेदस्य वर्तते। उदाहरणानि तु दास्यन्ते एव
एवं ध्वनिः पंचविधः अस्ति। रसरूपः, वस्तुरूपः, अलंकाररूपः, अर्थांतर संक्रमित वाच्यः, अत्यंत तिरस्कृत वाच्यश्च। तो एवं पंचात्मके ध्वनौ पंच आत्मानः प्रकाराः यस्य तस्मिन् ध्वनौ परमरमणीयः अतीवरमणीयः वर्तते रसध्वनिः। एतेषु ध्वनेः उत्तम काव्यस्य वा प्रकारेषु रसध्वनिः यः प्रकारः वर्तते स परमरमणीयः भवति रसध्वनिः। और रसध्वनिः यः वर्तते काव्यम उत्तमोत्तमं काव्यम, तस्य काव्यस्य आत्मा भवति रसः। यथा शरीरे सारभूतः पदार्थः उत्कृष्टतमः पदार्थः आत्मा भवति। आत्मानं विना इदं शरीरं निष्प्राणं भवति। शीर्यते इदं शरीरं। तो शरीरे यथा आत्मा प्रधानभूतः, शरीरम इदं आत्मनः भोगाय वर्तते। आत्मा शरीराय नास्ति। यह पदार्थः कस्मैचित् भवति स अप्रधानं भवति। यथा स्वर्णं कुंडलाय भवति, अतः स्वर्णं कुंडलं प्रति अप्रधानम् उपकारकम् अस्ति, अंगम अस्ति। तथैव आत्मनः भोगाय शरीरं भवति। शरीरे ही आत्मना सुख दुःखयोः भोगः क्रियते। तो आत्मने इदं शरीरं वर्तते। अतः शरीरं भोग साधनत्वेन आत्मानं प्रति उपकारकं गुणः अंगम वर्तते। तो शरीरे यथा आत्मा प्रधानभूतः तथैव रसध्वनिः यत् वर्तते उत्तमोत्तमं काव्यं तस्य आत्मा रसः अस्ति। स रसः कः इति सर्वप्रथमं निरूप्यते, शब्दद्वारा बोध्यते इति अग्रिमस्य ग्रन्थस्य अभिप्रायः अस्ति। ग्रन्थस्य वाक्यम् अस्ति एवं अनेन प्रकारेण पंचात्मके ध्वनौ पंच प्रकारे ध्वनिकाव्ये रसध्वनेः परमरमणीयतया रसध्वनेः अत्यंतरमणीयतया अत्यंतम आह्लादकतया रसध्वनेः परमरमणीयतया तस्य आत्मा तदात्मा रसः तावत् तावत् अर्थात प्रथमम अभिधीयते
उच्यते शब्देन रसस्य स्वरूपं प्रतिपाद्यते यतो हि रसध्वनिः परमरमणीयः पंचविधेषु ध्वनिषु पंच प्रकारेषु उत्तमोत्तम काव्येषु रसध्वनिः परमरमणीयः भवति। अतः तस्य आत्मा रसः पूर्वं निरूप्यते इति उक्तम्। एवं तत्र ध्वनेरुत्तमोत्तमस्यासंख्य भेदस्यापि इति आरभ्य अत्यंत तिरस्कृत वाच्यश्च इति ध्वनेः पंच भेदाः सूचिताः। यद्यपि ध्वनेः पंचैव भेदाः न भवन्ति, असंख्याः सन्ति, किन्तु एवं संकलन बुद्ध्या पंचभेदाः सन्ति। तत्र रसध्वनिः परमरमणीयः सर्वोत्तमः वर्तते। अतः तस्य आत्मा रसः। तर्हि जिज्ञासा भवति रसः कः इति पूर्वं निरूप्यते। इतः अग्रे रसगंगाधरे रसस्वरूप निरूपणस्य प्रकरणम् अस्ति। अस्मिन् प्रकरणे ग्रंथकृता केचन पारिभाषिकाः शब्दाः प्रयुक्ताः सन्ति, येषाम् अर्थस्य ज्ञानं विना रसनिरूपण प्रकरण ग्रंथस्य यथार्थ ज्ञानं न संभवति। तत्र केचन शब्दाः सन्ति। अत्र रसनिरूपणे रसस्वरूप विषये 11 मतानि प्रतिपादितानि सन्ति। तत्र प्रथमं मतं वर्तते मम्मटादीनां, मम्मटस्य अभिनवगुप्तस्य च तदेव मतं वर्तते यद अत्र रसगंगाधरे रसनिरूपण प्रकरणे प्रथमतया निरूपितम् अस्ति। समुचित ललित सन्निवेश चारुणा इत्यारभ्य रत्यादिरेव रसः इति यावत्। एवं समुचित ललित इत्यारभ्य रत्यादिरेव रसः इति वाक्यं दीर्घं वर्तते। अतः प्रतिपदम् अस्य व्याख्यानम् उचितम् अस्ति। अतः प्रतिपदम् अस्य व्याख्या विधास्यते, अभिप्रायश्च प्रकाशयिष्यते। किन्तु इतः पूर्वं ये अत्र प्रयुक्ताः केचन वेदान्तादि शास्त्र प्रसिद्धाः शब्दाः सन्ति, तेषाम् अर्थस्य ज्ञानम् आवश्यकम्। अतः पूर्वं केषाञ्चित् शब्दानां विषये एवं वेदांत शास्त्रस्य या प्रक्रिया वर्तते तद विषये समासेन निरूपयिष्यते। किंचित अद्य सूच्यते। वेदांत शास्त्रस्य प्रतिपाद्यं ब्रह्म अस्ति। तत् चैतन्यं वर्तते, चित् वर्तते, तत् आनंदः अस्ति,
आनंदस्वरूपः अस्ति एवं सत्स्वरूपः अस्ति। अतएव सच्चिदानन्दः सदैव चिदेव आनन्दः इति स्वीक्रियते। एतादृशं ब्रह्म चैतन्यं वा यदस्ति तदेव सर्वं प्रकाशयति। सूर्यः अपि तस्य एव प्रकाशेन जगत् प्रकाशयति। इंद्रियाणि यानि सन्ति तानि अपि तस्यैव प्रकाशेन प्रकाशितानि सन्ति। स परम प्रकाशकः सच्चिदानन्दः स एव स ब्रह्म पदार्थः अस्ति। स वर्तते एकः, एकमेव अस्ति, एकमेव अद्वितीयं ब्रह्म इति। तस्य शक्तिः वर्तते या अविद्या माया च उच्यते। सा अविद्या विद्यायाः अभावरूपा नास्ति, भावभूता वर्तते। अविद्यातः अविद्यया उपहितं ब्रह्म चैतन्यं तत्तद् घटपटादि प्रकारेण प्रतीयते इति अस्ति। अविद्या जन्यानि अंतःकरणानि सन्ति, इंद्रियाणि सन्ति। तत् ब्रह्म यद्यपि एकम् अस्ति, किन्तु अंतःकरणानाम् अनेकत्वेन तद् चैतन्यं ब्रह्म त्रिधा स्वीक्रियते। तस्य चैतन्यस्य विभागः अस्ति प्रमातृचैतन्यम् एवं प्रमाणचैतन्यं विषयचैतन्यं चेति। अंतःकरणं यद्वर्तते तेन अंतःकरणेन अवच्छिन्नं परिवृतं चैतन्यं प्रमातृचैतन्यम् उच्यते। यथा आकाशः एक एव, किन्तु घटादयः ये सन्ति तैः परिच्छिन्नः सन् आकाशः अनेकविधः प्रतिभाति घटाकाशः। एवं भित्तिभिः परिच्छिन्नः आकाशः, परिवृतः आकाशः गृहाकाशः उच्यते। तथैव अंतःकरणेन परिच्छिन्नं यः ब्रह्मणः अंशः यद्यपि स निरंशः, तथापि व्यवहार दृष्ट्या वक्तुं शक्यते कि अंतःकरणेन अवच्छिन्नं चैतन्यं प्रमाता भवति। वयं यदा घटं पश्यामः तदा वेदान्तस्य प्रक्रिया वर्तते
यत् अंतःकरणं तैजसम् अस्ति तत् इंद्रिय रूपेण चक्षुरिंद्रिय रूपेण प्रणालेन बहिः निश्चरति। एवं अंतःकरणं चक्षुरिंद्रिय द्वारा निःसृत्य घट देशं गच्छति। तत्र इंद्रिय घट मध्ये या अंतःकरणस्य वृत्तिः भवति दंडाकारा वृत्तिः सा प्रमाणम् उच्यते। चैतन्यं तु सर्वत्र व्यापकं तेन प्रमाणेन अवच्छिन्नं यत् वर्तते चैतन्यं तदुच्यते प्रमाण चैतन्यम्। सा एव अंतःकरण वृत्तिः यदा घटदेशं गच्छति तर्हि घटाकारं गृह्णाति। तो घटाकारा या वर्तते अंतःकरण वृत्तिः या अस्ति सा विषयाकारा या वर्तते वृत्तिः तया वृत्त्या अवच्छिन्नं चैतन्यं विषय चैतन्यम् उच्यते। एवं ज्ञातुं शक्यते यत् यथा तडागे जलं भवति तज्जलं मध्ये प्रणालद्वारा बहिः निश्चरति। तज्जलं प्रणालद्वारा बहिः निःसृत्य क्षेत्रे गच्छति। तर्हि तज्जलं क्षेत्रस्य आकारं गृह्णाति। यदि त्रिकोणं क्षेत्रं भवति तर्हि जलम् अपि त्रिकोणाकारं भवति। यदि चतुष्कोणं भवति तर्हि चतुष्कोणाकारं जलं भवति। अत्र तडागे जलं वर्तते, मध्ये यदा प्रणालद्वारा गच्छति तर्हि तस्य जलस्य आकारः दंडवत् भवति। तादृशः एव दंडाकारः यः वर्तते, दंडाकारा या अंतःकरणस्य वृत्तिः वर्तते सा प्रमाणम् उच्यते। चैतन्यं तु बहिः अस्ति, सर्वत्र व्यापकम् अस्ति, अंतःकरणेऽपि वर्तते, अन्तः अपि अस्ति, सर्वत्र वर्तते। तो अंतःकरण रूपेण अवच्छेदकेन परिवृतं चैतन्यं प्रमातृ चैतन्यम् उच्यते। एवं विषयेन्द्रिय मध्ये अंतःकरणस्य या दंडाकारा वृत्तिः सा प्रमाणम् उच्यते। तेन प्रमाणेन अवच्छिन्नं परिवृतं तत्र चैतन्यं प्रमाण चैतन्यम्। एवं विषयाकारया वृत्त्या परिच्छिन्नं चैतन्यं विषय चैतन्यम् उच्यते। एवं अंतःकरणस्य तद्वृत्तेश्च भेदेन एकमपि चैतन्यं त्रिधा मन्यते। ऐसा प्रक्रिया अत्र ज्ञातव्या भवति। यतो हि रसः यः वर्तते स अत्र रसप्रतीतेः प्रत्यक्षतापि प्रतिपादिता अग्रे वर्तते।
इत्थम अंतःकरणावच्छिन्नं चैतन्यं प्रमाता अस्ति। अंतःकरणावच्छिन्नं चैतन्यं अंतःकरणस्य प्रभावेन प्रभावितं भवति। अंतःकरणं त्रिगुणं वर्तते, तत्र सुख दुःखादयः रागद्वेषादयः भवन्ति। तो अंतःकरणं यदस्ति तत् यस्य चैतन्यस्य विशेषणं भवति तदेव प्रमात्री चैतन्यम्। अंतःकरणम् अंतःकरणरूपेण विशेषणेन विशिष्टं यत् वर्तते चैतन्यं तदेव प्रमात्री प्रमाता वा उच्यते। यथा श्वेतः गुणः गवि तिष्ठति तस्श्वेत गुणोपरक्तः स गौ प्रतीयते, तस्य वास्तवं स्वरूपं न ज्ञातुं शक्यते श्वेत गुणेन उपरक्तः। विशेषणस्य कार्यं भवति विशेषणं स्वरूपेण विशेष्यम् उपरञ्जयति। तो अंतःकरणस्य अंतःकरणेन परिच्छिन्नं तेन उपरक्तं यत् भवति चैतन्यं तत् प्रमात्री चैतन्यम् अस्ति। तच् चैतन्यं जडस्य अंतःकरणस्य प्रभावेन प्रभावितं भवति। अतः पूर्वम् अपरं च अनुसन्धातुं स्मर्तुं न शक्नोति, किन्तु अनुसन्धानं भवति यत् अहं पूर्वं बालः आसम्, तस्मिन् बाल्यकाले मया एतत् कृतम्, इदानीं युवदशायाम् एतत् क्रियते। एवं पूर्वापर पदार्थानुसन्धानं भवति। तो एतादृक् पूर्वापरानुसन्धानं वर्तते, तत् प्रमात्री चैतन्यं कर्तुं न शक्नोति। यतो हि स अंतःकरणस्य प्रभावेन प्रभावितं सत् जड़कल्पम् एव भवति। तो प्रमात्री चैतन्यम् अंतःकरणकाराबद्धं पूर्वापरम् अनुसन्धातुं न अर्हति। तर्हि यत् पूर्वापरस्य अनुसन्धानं भवति तत् कः करोति, किं चैतन्यं करोति? तर्हि तत्र कल्पितम् एकं चैतन्यम् अस्ति, साक्षी चैतन्यम्। तत् साक्षी चैतन्यम् अपि अनेक विधं भवति। यथा रामः वर्तते तो अंतःकरणेन प्रभावितं चैतन्यं तु प्रमात्री अस्ति, किंतु पूर्वापरयोः अनुसन्धात्री चैतन्यं यदस्ति तत् साक्षी चैतन्यं वर्तते। साक्षी चैतन्यम् अपि अनेक विधं भवति। तत्साक्षी चैतन्यस्य अंतःकरणम् उपाधिः भवति, विशेषणं न भवति। तो उपाधिः अन्यः वर्तते, विशेषणम् अन्यत् वर्तते। विशेषणं तद्भवति यः सोपरागेण विशेष्यम् उपरञ्जयति, किन्तु उपाधिः यः वर्तते स उपाधिः
अन्येभ्यः व्यावर्तयति किंतु स्वप्रभावं तत्र न न्यस्यति न जनयति। तो साक्षी चैतन्यम यदस्ति तस्य अंतःकरणं वर्तते उपाधि, किंतु प्रमात्री चैतन्यम यदस्ति तत् तस्य विशेषणं वर्तते। एवं अंतःकरण रूपस्य उपाधेः भेदात् अंतःकरण रूपाः अनेके उपाधयः सन्ति, नाना शरीरे उपाधयः सन्ति, तेषां भेदात् साक्षी चैतन्यमपि भिन्नं वर्तते। मम साक्षी चैतन्यं भिन्नम् अन्यस्य अन्यत् भिन्नं वर्तते। अतः साक्षी चैतन्यम एव प्रतिशरीरम पूर्वापरम अनुसंदधाति, न तु प्रमात्री चैतन्यम। तत्तु तत्र अंतःकरणस्य प्रभावेन प्रभावितं भवति। तो एवं वक्तुं शक्यते अंतःकरणेन विशिष्टं चैतन्यं प्रमात्री चैतन्यम्, अंतःकरणेन उपहितं चैतन्यं साक्षी चैतन्यम्। तदेव साक्षी अस्ति। अस्य शब्दस्य प्रयोगः अग्रे कृतः वर्तते। रसः साक्षी भाष्यः अस्ति। तो साक्षी कः वर्तते? तर्हि अंतःकरणेन उपहितं चैतन्यं यदस्ति तत् साक्षी उच्यते, और अंतःकरणेन परिच्छिन्नं विशिष्टं यदस्ति चैतन्यं तच्चैतन्यं प्रमात्री चैतन्यम् उच्यते। रसास्वाद काले एवं भवति, अंतःकरणस्य प्रभावः निरस्तः भवति, तेन प्रमात्री चैतन्यस्यापि कृते अंतःकरणम् उपाधिः जायते, अर्थात प्रमात्री चैतन्यं साक्षी चैतन्य रूपेण परिणतं भवति। अतः प्रमात्री चैतन्यस्य साक्षी चैतन्य रूपेण यः उदयः वर्तते स एव अपरिमित प्रमात्री भावः अस्ति इति अग्रे प्रतिपादयिष्यते। अतः साक्षी शब्दस्य अर्थः पूर्वं ज्ञातव्यः। एवं अन्येपि द्वित्राः पंचशाः शब्दाः सन्ति, तेषामपि अर्थाः ज्ञातव्याः। तद्विषये अपरस्मिन् दिने प्रतिपादयिष्यते। तत्पश्चात् रसनिरूपण प्रकरणे प्रथममतस्य प्रतिपादकः यः ग्रन्थः वर्तते तद्विषये विचारयिष्यते।